प्रवचनगुं सन्धाना विद्या अनाधिप्रजा आगापूर्वरूपा विदोत्तररूपनिहोत्रमनुजानाति ओमिति ब्रह्मा प्रसौरेति ओमिति ब्रह्मा प्रवक्ष तपस्य स्वाध्याय प्रवचने च तेन देवाय जगता स्वाध्यार्षयस्य ज्ञाश्रये तस्मात् एकेशो भयाधदः भावो अजज्ञे तस्मात् जाता अजावयः यत्पुरुषं यदरुः अतिथाभ्यकल्पयन् मुखङ्गिमस्य गोपूरुतरस्य यद्वैश्यः सद्यः आदित्यवर्णं तमसः पुरस्तात् तमेवं विद्वानमृत इह भवति नान्यपर्वेभ्यो जातः नमो रुद्राय ब्राह्मणये वृषं ब्राह्मणं पत्नीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य त्वां वृणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तव वृक्षोतबिल्वः प्रणादि उदवती समितराजिवके पयस्पतिरिद्धिरासानोऽस्तु எடுத்துட்டு